याद स्थापयामि पूजयामि। हरि ओम। आधारभूता जगत्स्वमेका महेश्वरूपेण्यतः स्थितासि अपांसरोपस्थितिया त्वयैकदाप्यायते कृष्णमनङ्गवीर्ये। आधारशक्त्यै नमः। भूम्यै नमः। वसुन्धरायै नमः। हरे ओम। स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहस्पतिर्मरुतः वृष्णिमाकरः शुभं जावानो विदधेको जगमयः अग्निरधिवा मनवासोदचक्षसो विश्वेनो देव अवसागमन्ये भद्रं कर्णेगे संयामदेव भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्त्वाम् विद्याबलं देवबलं तदेव लक्ष्मीपते त्रियुगास्मरामि लाभतेषां जयतेषां उदत्तेषां पराजयः तेषामिन्द्रियमरक्षामोदयस्थो जनार्दनः वक्रतुण्डं महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्भवानी श्रीमती मम अनन्याक्षेपते तेषामित्याभियुक्तानां योगं चैवं वहाम्यहम् स्मृते सकल कल्याणं भाग्यं यत्र जायते पुरुषं तं जं नित्यं भजामि शरणं हरिं विश्वेशं माधवं तुङ्गिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां त्वमेव माधवम्।